व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयात्तनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सुहृदयाः सज्जनाः एतस्य संस्कृत शौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य चतुर्थपादस्य विचारः प्रचलति। अद्य बहुव्रीहौ संख्ये डज बहुगणात् ऋक्पूरब्धूः पथामानक्षे अक्षौ दर्शनात् अचतुर विचतुर सुचतुर स्त्री पुंस धेन्वडुहर्क साम वाङ्मनसाक्षी भ्रुवदार गवोर्वष्ठीव पदष्ठीव नक्तन्दिव रात्रिन्दिव हरद्दिव सरजसि निःश्रेयस पुरुषायुष व्यायुष त्रयायुषर्ग्यजुष जातोक्ष महोक्ष वृद्धोक्षोप शून गोष्ठश्वाः ब्रह्महस्तिभ्यां वर्चसः इत्येतेषां सूत्राणां व्याख्यानं भवति। तत्रादौ बहुव्रीहौ संख्ये डज बहुगुणात् अत्र सूत्रे पूर्वं काशिकारीत्या अनन्तरं भाष्यदृष्ट्या विचारः भवति। अत्र काशिकाकारः एतत्सूत्रं व्याचक्षाणः कथयति यत् संख्ये ये बहुव्रीहि संख्ये यह बहुव्रीहि समासः वर्तते तस्मात् अबहुगणान्तात् अत्र डच् प्रत्ययः भवति। तत्र संख्यायाभ्यासन्न इति सूत्रेण विहितः यह बहुव्रीहिः तस्यैव अत्र ग्रहणं भवति। यथा अत्र उपदशाः एतद् दशानां समीपे इति उपदशाः अत्र यत् सूत्रम् अत्र वर्तते बहुव्रीहि समास विषयकः अत्र तद्विषये यथा अत्र सूत्रमपि काशिकाकारेण अत्र विलिखितं संख्याभ्यासन्ना दूराधिक संख्या संख्येये तेन सूत्रेण अत्र समासः भवति। एतत् सूत्रस्य विषये अत्र सिद्धान्तकौमुदीकारः अपि एतस्य सम्यक् व्याख्यानं विदधाति। सः कथयति यत् संख्येयार्थया संख्याव्ययासन्न दूराधिक संख्याः शब्दाः समस्यन्ते तत्र तस्य बहुव्रीहि इति संज्ञा भवति। यथा दशानां समीपे ये सन्ति ते उपदशाः एवं अत्र तत्र दशानां समीपे एकः इति एकादश नव इति नवदश एवं रूपेण अत्र विचारः वर्तते। अत्र एवमेव अत्र दशानां समीपे उपदशाः विंशतेः समीपम् उपविंशाः त्रिंशत् समीपे त्रिंशतां समीपे उपत्रिंशता एवं रूपेण एवं
आसन्नाः दशानाम् आसन्ना इति आसन्नदशा दशानाम् अदूरे इति अदूरदशाः एवं रूपेण एतत्र समासाः वर्तन्ते। तत्रैव अत्र अनेन सूत्रेण यत्र समासः भवति तत्र अनेन सूत्रेण अर्थात बहुव्रीहि संख्या संख्ये डज बहुगुणात् इति सूत्रेण अत्र डच प्रत्ययः समासान्तः भवति इत्युक्तं वर्तते। अत्र उपदशाः उपविंशाः उपत्रिंशाः आसन्नदशाः अदूरदशाः अधिकदशाः द्वित्राः पंचशाः पंचदशाः एते प्रयोगाः अत्र कथिताः वर्तन्ते। संख्ये इति किं चित्रगुः शबलगु अत्र संख्ये भवतु चित्रा गावः अस्य शबला गावः अस्य इति अत्र यद्यपि बहुव्रीहि समासः वर्तते किन्तु संख्ये विषयकः अत्र समासः नास्ति अतः एतत् सूत्रस्य प्रवृत्तिः अत्र न भवति। अबहुगणात् इति किम् अत्र बहुशब्दः गणशब्दः उत्तरपदत्वेन न भवेत् तदा भवति। अत्र किल यथा अत्र बहुशब्दः वर्तते उप बहवः बहूनां समीपे इति उप बहवः गणानां समीपे इति उपगणाः अत्र डच् प्रत्ययः न भवति अनेन अज्ञायते। अत्र स्वरे विवेश डच् प्रत्यये कृते सति चित्वात् अन्तोदात्तः भवति इच्छिता इति सूत्रेण। डच् प्रकरणे संख्यायाः तत्पुरुषस्योपसंख्यानं कर्तव्यं नृस्त्रिंशत्यार्थम्। अत्र एतद्वार्तिकमस्ति तद्वार्तिकं कथयति डच् प्रकरणे अर्थात् डच् विधान प्रकरणे संख्यायाः तत्पुरुषस्य उपसंख्यानं संख्यायाः तत्पुरुषस्यापि उपसंख्यानं कर्तव्यं यथा निर्त्रिंशाद्यर्थं निर्गताः त्रिंशत् यस्मात् एवं स्थल विशेषे निर्गतानि त्रिंशतः निस्त्रिंशतानि वर्षाणि देवदत्तस्य एवं अत्र प्रयोगः वर्तते। तत्र निर्त्रिंशतात् इत्येवं भूतानां प्रयोगाणां सिद्ध्यर्थम् एतत् वार्तिकम् अत्र कथितं वर्तते। एवं निश्चत्वारिंशानि यज्ञदत्तस्य निर्गतः 30 अङ्गुल्येभ्यः निर्त्रिंशः खड्गः एवं भूतानां प्रयोगाणां सिद्धये अत्र डच् प्रकरणे एते शब्दाः अत्र साधुत्वेन व्याख्याताः वर्तन्ते। इत्थमत्र एतस्य सूत्रस्य विषये काशिका ग्रन्थे विचारः सञ्जातः। अधुना वयं भाष्यदृष्ट्या विचारयामः। डच् प्रकरणे संख्यायाः तत्पुरुषस्य उपसंख्यानं निस्त्रिंशाद्यर्थम् इति वार्तिकम् अत्र प्रस्तौति भाष्यकारः। स कथे डच् प्रकरणे संख्यायाः तत्पुरुषस्य उपसंख्यानं कर्तव्यम्। यद्यपि तत्र बहुव्रीहौ संख्ये इत्यत्र बहुव्रीहि समासस्य कथनं वर्तते अत्र निस्त्रिंशादि प्रयोगाणां सिद्धये अत्र डच् विधानाय तत्पुरुष समासोऽपि गृह्यते तात्पर्यमित्थमस्ति। अन्यथा सर्वत्र बहुव्रीहौ एव डच् भवति अन्यत्र न भवति एवं रूपेण अत्र कथितमस्ति। तेन अत्र किं प्रयोजनं निस्त्रिंशाद्यर्थं निस्त्रिंशानि वर्षाणि निश्चत्वारिंशानि वर्षाणि अर्थात् निर्गतानि 30 वर्षाणि यस्मात् यस्य एवं भूतानि निस्त्रिंशानि वर्षाणि एवं निश्चत्वारिंशानि वर्षाणि अत्र डच् प्रत्यये कृते अत्र निस्त्रिंशानि निश्चत्वारिंशानि एवं रूपेण तत्र प्रयोगः सिद्ध्यति। अग्रे तावत् एकम् अपरमपि वार्तिकमस्ति अन्यत्राधिकलोपात् अन्यत्र अधिकलोपात् इति वक्तव्यम्। यथा अत्र प्रयोगः भवति इह मा भूत् एकाधिका विंशतिः इति एकविंशतिः। अत्र एकाधिका विंशतिः इति एकविंशत्यत्र अधिक शब्दस्य लोपः भवति इति कथनस्य आशयः। किन्तु अत्र डच् प्रत्ययः न भवति। व्यधिका विंशतिः इति द्वाविंशतिः अव्ययादेरिति च वक्तव्यम्। अत्र अव्ययादिः यदा भवति तदा भवति इत्यर्थः। अर्थात्
अव्ययासन्न संख्याभ्यासन्न अधिक संख्या संख्ये इति विषये भवति इत्यर्थः। सर्वत्र न भवति। तो यह न भवति गोत्रिंशत् गोचत्वारिंशत् अत्र न भवति। प्रश्न भवति किम् अव्ययादिरिति वक्तव्यं वा न वा वक्तव्यं तत्तर्हि वक्तव्यम् इति भाष्यकारः पृच्छति। तदैव उत्तरत्यपि यद्यपि एतदुच्यते अथवै तर्हि अन्यत्र अधिकलोपात् इत्येतन्न क्रियते। अन्यत्र अधिकलोपात् इत्येतन्न क्रियते। एवं रूपेण तत्र विचारः एतस्य सूत्रस्य विषये अत्र भाष्यग्रन्थे वर्तते। एवं रूपेण अत्र व्याख्यातमस्ति। अग्रे तावत् सूत्रं वर्तते ऋक्पूरब्धूः पथा मानक्षे। एतत् सूत्रस्य विषये काशिका ग्रन्थे विचारः वर्तते। बहुव्रीहौ इति न स्वर्ग्यते सामान्येन विधानं। बहुव्रीहित न स्वर्यते इत्यर्थः इत्यस्य किं तात्पर्यं वर्तते। अर्थात् यत् पूर्वसूत्रमस्ति बहुव्रीहो संख्येये डज बहुगुणा, तो अत्र बहुव्रीहि इत्यत्र स्वरितत्व प्रतिज्ञा नास्ति येन तस्य उत्तरसूत्रेषु अनुवृत्तिर्भवेत् इति तात्पर्यं भवति। बहुव्रीहो इति न स्वर्यते इत्यस्य तात्पर्यं किमस्ति कि ऋक्पुरग्धू पथा मानक्षे इति सूत्रं सामान्येन यः कोऽपि समासः भवेत्। अव्ययीभाव समासो वा स्यात्, तत्पुरुष समासो वा स्यात्, बहुव्रीहि समासो वा स्यात्, द्वन्द्व समासो वा स्यात्, यत् कोऽपि समासः स्यात् यः कश्चिदपि सर्वत्र ऋक् पूः अप धूः पथ एतेषां शब्दानाम् अर्थात् ऋक् शब्दः, पुरुष शब्दः, अप शब्दः, धुर् शब्दः, पथिर् शब्दः एतदन्ताः ये समासाः सन्ति तेषां समासानाम् अकारः समासान्त प्रत्ययः भवति। किन्तु अत्र एतेभ्यः ऋक् प्रभृतिभ्यः प्राक् अत्र अक्ष शब्दः न भवेत्। आनक्षे इत्युक्तमस्ति। तो समासान्तः अक्षेन सामर्थ्यात् धुर एतत् विशेषणं। तर्हि अक्ष इत्यस्य विशेषणत्वेन कस्य विशेषणत्वेन ग्रहणं भवति इत्युक्ते अत्र ऋक् शब्दस्य, पुरुष शब्दस्य, अप शब्दस्य ग्रहणं न भवति एवं पथ शब्दस्य ग्रहणं भवति। केवलं धुर् शब्दस्य उक्तं वर्तते। सामर्थ्यात् धुर् एतद् विशेषणं ऋगादीनां न भवति इति तत्र प्रतिपादितवान् काशिकाकारः। अक्ष संबंधिनी याधुः तदन्तस्य न भवति इत्यर्थः एतस्य तात्पर्यं भवति। तो एवं अनृचः न ऋचः इति अनृचः बह्व्यश्च ताः ऋचः इति वव्ऋचः, ऋचः अर्धम् इति अर्धर्चः, ललाटपूरं ललाटस्य पूर्वम् इति ललाटस्य पूः इति ललाटपूरं, नन्द्याः पूः इति नान्दीपूरम्, एवं द्वीपम् इति शब्दः, अन्तरीपम् इति शब्दः, समीपम् इति शब्दः, एवं एते शब्दाः अपि तथैव कृताः वर्तन्ते। एवं धुर् इति शब्दविषये राजधुरा महाधुरः इति एवं राज्ञा धूः महति एवं तत्र महतः तत्र राज्ञः धूः इति राजधूः एवं महाधूः इत्यत्रापि महाधुरः इति भवति। पथिन् इत्यस्य स्थलपथः जलपथः एवं स्थलस्य पन्थाः इति स्थलपथः, जलस्य पन्थाः इति जलपथः। अनक्षे इति किम् अक्षस्य धूः इति अक्षधूः। अत्र तु समासः भवति किन्तु समासान्त अत्र अप्रत्ययः न भवति इत्यर्थः। दृढधूः अक्षधूः इत्येव रूपेण वर्तते। अनृचः माणविको ज्ञेयः बहुऋचश्चरणाख्यायम्। अनृचः अत्र माणवकस्य विशेषणं भवति। बहुऋचः इति चरणानां भवति। अनृचः माणवकः, बहुऋचः ब्राह्मणः। अनृक्कं साम बहुऋक्कं सूक्तम् इत्यत्र न भवति। अत्र एवं उक्तमस्ति। इत्थम् एतत् सूत्रस्य व्याख्यानम् अत्र विहितं
काशिकाकारेण। अधुना भाष्यदृशा वयं विचारयामः। भाष्यकारः अत्र विषये किं कथयति। अनक्ष इति कथम् इदं विज्ञायते, अर्थात अनक्ष इत्यस्य किं तात्पर्यम्। न चेत् अक्षधूः अन्तः समासः इति आहेषु न चेत् अक्षा समासार्थ इति। अर्थात अत्र न चेत् अक्षधूः अन्तः, अर्थात अत्र अक्ष शब्दात् धूः अन्तः चेत् न भवति, तदा तत्र चेत् भवति, तत्र न भवति, अत्र समासान्त प्रत्ययः। अथवा एवं तात्पर्यम्, अथवा आहुषित न चेत् अक्षा समासार्थ, अत्र अक्षा समासार्थ न भवति चेत् तदा तत्र प्रत्ययः भवति, अर्थात अप्रत्ययः भवति। किञ्चातः अत्र किं विचारणीयम्। भाष्यकारः कथयति यदि विज्ञायते न चेत् अक्षधूः अन्तः समासः इति सिद्धम् अक्षस्य धूः अक्षधूः इति चेत् अत्र अक्षशब्दात् अनन्तरं धूः शब्दः अन्तः नास्ति, तदा समासे अत्र अप्रत्ययः समासान्तः न भवति। अत्र तेन सिद्धम् अक्षस्य धूः अक्षधूः इति प्रयोगः सिद्ध्यति। इदं तु न सिद्ध्यति दृढधूः अयम् अक्षः, किन्तु दृढधूः अयम् अक्षः इति न सिद्ध्यति। अस्तु तर्हि न चेद अक्षः समासार्थः, अक्षः तत्र समासार्थः न भवति चेत् तदा वयं तत्र स्वीकुर्मः, तत्र अप्रत्ययः न भवति। तो सिद्धं दृढधूः अक्ष इत्यपि सिद्धं भवति। इदं तु न सिद्ध्यति अक्षस्य धूः अक्षधूः इति न सिद्ध्यति। एवं तात्पर्यं भवति। अत्र क्षम्यताम्, अत्र प्रदीपकारस्य किमपि कथनं वर्तते। यद्यक्ष इति स्वरूपग्रहणम् अक्षे पूर्वपदे धूः अन्तः धूरन्तात् समासान्तः न भवति इति अर्थः चेत् स्वीक्रियते, तदा न चेद् अक्षधूः अन्तः समासः इत्ययं पक्षः भवति। यदा तु अक्ष इत्यर्थ ग्रहणं तदा न चेत् अक्षा समासार्थः इत्ययं पक्षः। उभयथा च दोष प्रसंगः इति मत्वात्र प्रश्नः। अक्षधूः अन्तः इत्यस्य अयम् अर्थः भवति अक्ष शब्दस्य यः समीपे धूः शब्दः तदन्तः यः समासः तत्र समासान्तः प्रत्ययः न भवति इति तात्पर्यं भवति। एवं कैयटः एतस्य व्याख्यानं कृतवान्। तस्यैव समर्थनम् अत्र उद्योतकारोऽपि ददाति। अग्रे तावत् भाष्यकारः कथयति एवं तर्हि नैवं विज्ञायते न चेत् अक्षधूः अन्तः समासः इति न चेदक्षः समासार्थ इति उभयोः पक्षयोः तत्र स्वीकारः न भवति। कथं तर्हि अत्र प्रश्नः भवति, कथं न उभयोः पक्षयोः तत्र स्वीकारः अत्र भवति। एतद्विषये उच्यते यत् न चेद् अक्षस्य धूः इति, न चेत् अक्षस्य धूः इति एवं च कृत्वा नापि चेद् अक्षधूः अन्तः समासः इति विज्ञायते। न चेद् अक्षस्य धूः इति पक्षात्र स्वीक्रियते। एवं च कृत्वा नापि न चेद् अक्षधूः अन्तः समासः इति विज्ञायते, नापि चेद् अक्षः समासार्थ इति विज्ञायते। तर्हि किम् अथ उभयोर्न भवति, अर्थात् द्वयोः पक्षयोः विषये अत्र यः अक्षधूः विषयकः तद् यत्र कुत्रापि समासः तत्र कुत्रापि तत्र समासान्तः अप्रत्ययः न भवति। तत्र अनक्षे इत्यस्य तात्पर्यं भाष्यकारः बोधितवान्। अग्रे तावत् सूत्रं वर्तते अक्षणो दर्शनात्। अक्षणो दर्शनात् इति सूत्रविषये अत्र काशिकाकारः कथयति यत् अच् इति अनुवर्तते। अच् इत्यस्य अनुवृत्तिः कस्मात् सूत्रात् भवति। तर्हि अक्षणो दर्शनात् इति सूत्रात् पूर्वं सूत्रं वर्तते अच् प्रत्यन्यव पूर्वात् सामलोम्नः। तो अच् प्रत्यन्यव पूर्वात् सामलोम्नः इति सूत्रात् अच् पदस्य अनुवृत्तिर्भवति अक्षणो दर्शनात् इति सूत्रे। तेन दर्शनात् अन्यत्र, अर्थात दर्शन विषय भिन्ने विषये अत्र यः अक्षि शब्दः तदन्तात् समासात् अच समासान्त प्रत्ययः भवति। यथा लवणाक्षं पुष्कराक्षम्, अत्र लवणे इव अक्षिणी यस्य पुष्करे इव अक्षिणी यस्य एवं रूपेण तत्र
समासः या लवणम इव लवणे इव अक्षिणी पुष्करे इव लक्षणी एवं रूपेण उपमितं व्याघ्रादिभिः इति सूत्रेण अत्र समासः भवति। तत्र एवमपि तत्र अक्षिणी लवणे इव अक्षिणी तत्र पुष्करे इव एवं रूपेण अत्र उपमितं व्याघ्रादिभिः समासः अत्र भवति। समासे सति अनेन सूत्रेण अच समासान्त प्रत्ययः भवति। तेन लवणाक्षम पुष्कराक्षम इति प्रयोगद्वयं सिद्ध्यति। अदर्शनात् इति किम्? अदर्शनात् इति कथम्? ब्राह्मणाक्षी, ब्राह्मणस्य अक्षिणी इति ब्राह्मणाक्षी अत्र भवति। अत्र अक्षि शब्दः अत्र दर्शनवाची वर्तते। अदर्शनवाची न, अतः अत्र अच् प्रत्ययः न भवति। प्रश्नः भवति कथं कवराक्षं गवाक्षमिति अश्वादीनां मुखप्रच्छालनार्थं बहुच्छिद्रं कवराक्षं तेनापि हि दृश्यते गवाक्षेण च नैष दोषः चक्षुपर्यायवचनः दर्शनशब्दः प्राणाङ्गवचनः इह आश्रीयते। अत्र कस्य अक्षिशब्दस्य ग्रहणं भवति? तत्र अथ कथं कवराक्षं गवाक्षम् इति, कवराक्षम् इत्यत्रापि अच् प्रत्ययः, गवाक्षम् इति अच् प्रत्ययः वर्तते। तर्हि अत्र कथं भवति? उच्यते अश्वादीनां मुखप्रच्छालनार्थं बहुच्छिद्रात्मकं यत् पात्रं भवति तस्य कवराक्षम् इति संज्ञा भवति। तेनापि हि दृश्यते एवं गवाक्षेण इत्यपि वर्तते। अत्र कारणमित्थं वर्तते, अत्र दर्शन शब्दः यः वर्तते चक्षु पर्यायवचनः दर्शन शब्दः वर्तते अत्र, न तु सामान्यरूपेण प्राण्यङ्गवचनः इह आश्रीयते। अत्र चक्षुः पर्यायवचनः दर्शन शब्दः प्राण्यङ्गवचनः अर्थात् प्राण्यङ्गवाची अक्षिशब्दस्य ग्रहणं भवति। अत्र छिद्रवाची अक्षिशब्दस्य ग्रहणं न भवति अदर्शन इत्यत्र। तेन तत्र दर्शन भिन्नार्थे विद्यमानः अक्षिशब्दः वर्तते, तत्र समासे अप्रत्ययः भवत्येव इति यस्य आशयः। तो एवं रूपेण एतस्य व्याख्यानम् अत्र कृतं वर्तते काशिका ग्रन्थे। पश्यामस्तावत् भाष्ये। भाष्ये किमस्ति? अक्षिणो दर्शनात् इति भाष्ये भाष्यकारः कथयति अदर्शनात् इत्युच्यते तत्र इदं न सिद्ध्यति कवराक्षम्। अदर्शनात् इत्युच्यते कवराक्षम् इत्यत्र न सिद्ध्यति। कवराक्षं कथं न सिद्ध्यति इति विषये अत्र कैयटः सम्यक् व्याख्याति। सः कथयति अदर्शनात् इति वचनात् अक्षीवत् तत्र अक्षीवाक्षीत्यक्षिसदृशार्थवृत्तिरिह अक्षिशब्दः उपात्तः। तो अक्षद अदर्शनात् इत्यनेन अक्षी अक्षी इव अक्षि इति अक्षि सदृशार्थः, अक्षि सदृशः यः अर्थः तद विषयकः अत्र अक्षिशब्दः गृहीतः वर्तते। लवणाक्षम् इत्यस्य उदाहरणं वर्तते। दर्शनवाचित्यतो ब्राह्मणाक्षि इत्यादौ समासान्त प्रत्ययः न भवति, समासान्ताभावः। कवराक्षम् इत्यत्र बहु अश्वानां बहुच्छिद्रकं मुखावरणम् इच्यते। मुखावरणम् अश्वानां बहुच्छिद्रात्मकं मुखावरणं यद् वर्तते तस्य नाम कवराक्षं भवति। तेन अश्वाः पश्यन्ति इति दर्शनत्वात् अत्र समासान्तस्य अप्रसङ्गः भवति। एवं गवाक्षः अपि वर्तते। गवाक्षत्वात् तत्र दर्शनं भवति, बहिः जनानां वस्तूनाम् अपि दर्शनं भवति। अतः अत्र कथं न भवति इति तात्पर्यं वर्तते। उच्यते अप्राण्याङ्गत्वात्, यतोहि अप्राण्याङ्गवाची अत्र वर्तते गवाक्षशब्दः कवराक्षशब्दः। फलतः अत्र अदर्शनात् इति निषेधः तत्र न प्रवर्तते इति कृत्वा तत्र अच् प्रत्ययः सिद्ध्यति इति तात्पर्यं भवति। एवमेव अदर्शनात् इति शक्यम् अकर्तुं कथं ब्राह्मणाक्षि क्षत्रियाक्षि अप्राण्याङ्गत्वात्। तात्पर्यं किं वर्तते? प्राण्याङ्गवाची यत्र अक्षशब्दः वर्तते तत्रैव अदर्शनात् इति निषेधः प्रवर्तते। यत्र च प्राण्याङ्गवाची अक्षिशब्दः नास्ति
तत्र अदर्शनात् इति निषेधः न प्रवर्तते तत्र अक्षान्तः यः कोऽपि समासः तत्र अच् प्रत्ययः समासान्तः भवत्येव इति भाष्य दृष्ट्या अत्र आगतम्। अत्र अदर्शनात् इत्यस्य प्रत्याख्यानं भगवान् भाष्यकारः कृतवान्। तत्र एतस्य प्रत्याख्यानं भवितुमर्हति वा न वा भवितुमर्हति। तत्र यतोहि अत्र भाष्यकारः व्याख्याति प्राणङ्गत्वम् इति तत्र आश्रियते। तर्हि अक्षिति शब्देन उभयोः ग्रहणं भवति। प्राण्यङ्गरूपस्यापि ग्रहणं भवति, अप्राण्यङ्गरूपस्यापि ग्रहणं भवति। अदर्शनात् इत्युक्ते तत्र प्राणि भिन्नाङ्गस्य ग्रहणं भवति इति तात्पर्यं तत्र स्वयमेव सूच्यते। अतः अत्र यद्यपि अक्षिशब्दात् तत्र व्याख्यानात् अप्राण्याङ्गात् इति वक्तव्यम् इति वक्तुं शक्यते, तथापि अप्राण्याङ्गात् इति वक्तव्यम् इत्युच्यते चेत् तर्हि अक्षणोप्राण्याङ्गात् इति तत्र दर्शनीयं स्यात्। तत्र किं भवेत्, अत्र गौरवं स्यात्। अक्षणोदर्शनात् इत्युच्यते चेत् तर्हि तादृश गौरवाभावः। किन्तु भाष्यकारस्य एकं चिन्तनं मुख्यं वर्तते यत् स्पष्टप्रतिपत्तये तथा व्याख्यातुं शक्यते इति कृत्वा तथा भगवान् भाष्यकारः एतस्य विषये अत्र कथितवान्। तो अत्र यतोहि अक्षणोदर्शनात् सामान्येन अक्षणः इति शब्दः अत्र वर्तते, तेन उभयोः ग्रहणं भवितुमर्हति। अदर्शनात् इत्यते तत्र अप्राण्यङ्गत्वात् इत्यनेनैव भवति। अत एव अत्र अदर्शनात् इति शक्यम् अकर्तुं कथं ब्राह्मणाः श्रुण्वन्ति प्राण्यङ्गात् इति वक्तव्यं। तो प्राण्यादिवक्तव्यम् इत्युक्ते तस्य तथा व्याख्यानं करणीयं वा, तादृशः शब्दो वा योजनीयः वा इति विकल्पः अत्र प्रतिपद्यते। अतः अत्र एतस्य व्याख्यानं करोति नागेशः। सः कथयति सूत्रस्य दर्शनशब्दः व्याख्यानेन चक्षुपर्यायः इति भावः। तो यदा चक्षुपर्याय उच्यते तो अदर्शनात् इति उच्यते अचक्षुपर्यायः अक्षिशब्दः, तस्य अत्र ग्रहणं भवति इति स्वतः सिद्ध्यति। अतः अत्र अदर्शनात् इति शक्यम् अकर्तुम् इत्यस्य तात्पर्यं भवति अत्र प्राण्यङ्ग भिन्नवाचकस्य दर्शनशब्दस्य अत्र ग्रहणं शक्यं कर्तुं, किन्तु प्राण्यङ्गवाची दर्शनशब्दस्य ग्रहणम् अत्र कर्तुं शक्यम् इति तात्पर्यम् अनेन बोध्यते इति वक्तुं शक्यते। अस्तु, तावत् अग्रे सूत्रं वर्तते अचतुर विचतुर सुचतुर स्त्री पुंस धेन्वडुहर् साम वाङ्मनसाक्षि भ्रुव दार गवोर्ष्ठीव पदष्ठीव नक्तन्दिव रात्रिन्दिवाहर्दिव सरसजस निःश्रेयस पुरुषायुष दिव्यायुष त्रयायुषाद्यायुष जातोक्ष महोक्ष वृद्धोक्षोप शून गोष्ठश्वाह इति सूत्रं वर्तते। एतस्य व्याख्यानं करोति काशिकाकारः सम्यक्तया। तत्र पूर्वं काशिकादृश्य वयं विचारयामः, अनन्तरं तत्र भाष्यरीत्या विचारः भवति। अत्र काशिकाकारः कथयति अच प्रत्ययान्ताः एते शब्दाः निपात्यन्ते। अर्थात् सर्वत्र अत्र अच प्रत्ययः भवति समासान्तः। समासे व्यवस्थापि निपातनादेव प्रतिपत्तव्यः। यद्यपि सामान्य रूपेण तत्र विग्रहे सति समास बोधकेन सूत्रेण समासे च कृते सति अनेन सूत्रेण समासान्त प्रत्यय कृतेपि तस्य सिद्धिर्भवितुमर्हेत्, तथापि समासे व्यवस्थापि निपातनादेव प्रतिपत्तव्या इति तात्पर्यं वर्तते। अर्थात् समास व्यवस्थापि निपातनादेव भवति एवं रूपेण तत्र प्रत्ययः भवति। तत्र कः कः समासः तत्स्थले विशेषे भवति इति इत्यपि ज्ञातव्यं वर्तते। तत्र काशिकाकारः कथयति अचतुर विचतुर सुचतुर एतेषु त्रिषु स्थलेषु
बहुव्रीहि समासः वर्तते। एवं अविद्यमानः चत्वारः इति अचतुरः, एवमेव विचतुर विशिष्टाः चत्वारः यत्र क्षेत्र विशेषः विचतुरः, एवं शोभनाः चत्वारः यस्मिन् स्थले तत्र सुचतुरः, एवं रूपेण बहुव्रीहि समासः। अदृश्यानि अविद्यमानि वा चत्वारि यस्य, एवं रूपेण अत्र विग्रहोऽपि यत्र दर्शितः। अदृश्यानि अविद्यमानानि वा चत्वारि यस्य सः अचतुरः, विगतानि चत्वारि यस्य विचतुरः, शोभनानि चत्वारि यस्य सः सुचतुरः, एवं अत्र विद्यते। ततः परे एकादश द्वन्द्वाः, अर्थात स्त्री पुंस, धेन्वडुः, ऋक्साम, वाङ्मनस, अक्षिभ्रू, भ्रुव, दार, गवोर्वष्ठीव इत्यादिषु एकादश स्थले अत्र द्वन्द्व समासः भवति। अतः स्त्री च पुमान् च स्त्री पुंसौ इह न भवति स्त्रियाः पुमान् इति स्त्री पुमान् अत्र न भवति। धेनुश्च अनड्वाश्च धेन्वडुहौ, ऋक् च साम च ऋक्सामे, वाक् च मनश्च इति वाङ्मनसे, अक्षि च भ्रुवौ च अक्षिभ्रुवं, दाराश्च गावश्च इति दारगवम्, ऊरू च अष्ठीवन्तौ च ऊर्वष्ठीवम्, टिलोपो अत्र निपात्यते। पादौ च अष्ठीवन्तौ इति पादष्ठीवम्, पादस्य अत्र पद्भावः भवति, तेन पदष्ठीवम् इति जायते। नक्तं च दिवा च इति नक्तं दिवम्, सप्तम्यर्थवृत्तयः अत्र अव्ययोः समासोपनिपातनादेव भवति, तेन रात्रौ च दिवा च इति रात्रिं दिवम्, पूर्वपदस्य मान्तत्वम् अत्र निपात्यते, निपाता तत्र वर्तते रात्रिं दिवम् इति भवति। अहनि च दिवा च अहर्निशम्, एवं रूपेण अत्र वर्तते। अत्र प्रश्नः भवति, ननु च पर्यायो इतो कथम् अनयोः द्वन्द्वः, अहर् दिवम् इति अहन् शब्दः एवं दिवः शब्दः, एतौ तत्र द्वौ अपि शब्दौ पर्यायो, अत्र द्वन्द्वः कथं भवितुमर्हति अहर् दिवम् इत्यत्र। ननु च पर्यायो इतो कथम् अनयोः द्वन्द्वः उच्यते। वीर्षायां द्वन्द्वो निपात्यते, वीर्षा अर्थे तद्वन्द्वः प्रतिदिनम् इत्यर्थ इति विषये द्वन्द्वः निपात्यते। अहन्यहन् इत्यर्थः। एकः अव्ययी भावः, अत्र एकः अत्र अव्ययी भावो भवति। साकल्ये, अत्र साकल्ये सरसजम् अभ्यवहरति, सरसजम् अभ्यवहरति, एवं रूपेण अत्र बहुव्रीहो न भवति। अत्र सह रजसा सरजः पंकजम तत्पुरुषः, अत्र तत्पुरुषः समासः भवति। सरसजम् अभ्यवहरति इत्यत्र साकल्य विषये अत्र वर्तते, अव्ययीभाव समासः अत्र वर्तते। सरजसम् इत्यत्र एकम्। एवं निश्चितं श्रेयः इति निःश्रेयसम्, निःश्रेयस्कः पुरुषः इत्यत्र न भवति षष्ठी, ततः षष्ठी सभा। पुरुषस्य आयुः पुरुषायुषम्, अत्र द्वन्द्वे न भवति पुरुषस्य आयुश्च इति पुरुषायुषः, अतो ततः दिगु समासस्य विषय वर्तते। द्वे आयुषी समाहृते द्व्यायुषं त्र्यायुषम्, इह न भवति द्वयोः आयुः द्व्यायुः त्र्यायुः इति अत्र, अतः द्वन्द्वः एव अत्र दिगु समासः अत्र स्वीकृतः। अन्य अग्रे पुनः अपि द्वन्द्वः समासः भवति। ऋक् च यजुश्च इति ऋग्यजुषम्, इह न भवति ऋग्यजुरस्योन्मुग्धस्य ऋग्यजुरुन्मुग्धः, अत्र न भवति। एवं जातादि पूर्वपदाः उक्ष शब्दान्ताः त्रयः कर्मधारे समासाः वर्तन्ते। जातोक्षः, महोक्षः, वृद्धोक्षः, त्रिषु स्थलेषु अत्र कर्मधारे समासः वर्तते। एवं बहुव्रीहो न भवति। जातोक्षाः ब्राह्मणाः, महोक्षाः वृद्धोक्षाः, अत्र एते अत्र बहुव्रीहि समासे कृते सति अत्र अच् प्रत्ययः न भवति। अग्रे तत्र अव्ययीभाव समासः। शूनः समीपम् उपशूनम्, अत्र टिलोपाभावः संप्रसारणं निपातनात् एव, ततः सप्तमी समासः भवति। गोष्ठेष्वाः इति गोष्ठस्वाः, अत्र यतोहि अत्र उपशून इति शब्दः अनन्तरं गोष्ठस्वा शब्दः, अत्र सप्तमी समासः। गोष्ठे अश्वाः इति गष्ठोश्वाः। चतुराः अच् प्रकरणे त्राभ्याम् उपसंख्यानम्, चतुराः अच् प्रकरणे
त्रिपाभ्याम अर्थात त्रिशब्दस्यापि ग्रहणं भवति उपाशब्दस्यापि ग्रहणं भवति इति अत्र वक्ति वार्तिकारः। तेन त्रयः चत्वारः अत्र त्रीणि चत्वारि यस्य इति त्रिचतुराः एवं चतुर्णां समीपे उपचतुराः एवं अत्र वर्तते। तो इत्थम् एतस्य सूत्रस्य सम्यक् व्याख्यानं समासप्रदर्शनपुरस्सरम् अत्र काशिकाकारेण व्याख्यानं कृतं वर्तते। अधुना वयं पश्यामः तावत् भाष्ये कीदृशः विचारः अत्र वर्तते। भाष्यकारः अत्र अधिकं न विचारयति, केवलं सामान्येन विचारं प्रस्तौति। स कथयति आद्याः त्रयः बहुव्रीहयः अदृष्टाः चतुर्णाम् अचतुरः विदृष्टाः चतुर्णां विचतुरः सुद्रष्टाः चतुर्णां सुचतुरः एवं रूपेण अत्र विग्रहः कृतो वर्तते। ततः परे एकादश द्वन्द्वाः वर्तन्ते स्त्रीपुंस धेन्वडुः ऋक्साम वाङ्मनस अक्षिभ्रुव दारगव उर्वष्ठीव पदष्ठीव नक्तन्दिव रात्रिदिव अहर्दिव एतेषां तत्र अत्र द्वन्द्वसमासः अनन्तरम् अत्र अनेन सूत्रेण अत्र अच् प्रत्ययनिपातनात् भवति। एकः अव्ययीभावः रजसः सह वर्तते इति रजसः सह रजसः इति स रजसम् ततः तत्पुरुषः निश्चितं श्रेयः इति निःश्रेयसम् ततः षष्ठी समासः पुरुषस्य यायुः पुरुषायुषम् एवं द्विगु तत्र द्वे द्विगु आयुषी द्वे आयुषी इति द्व्यायुषं त्रीणि आयुषी त्र्यायुषम् अनन्तरं द्वन्द्वसमासः ऋक् यजुस् इति ऋग् यजुषम् जातादयः उक्षान्ताः समानाधिकरणार्थात् कर्मधारय समासः जातः उक्षाः जातश्चासो उक्षा इति जातोक्षा महाश्चासो उक्ष इति महोक्षा वृद्धश्चासो उक्षा इति वृद्धोक्षा ततः अव्ययीभावः शुनः समीप उपशुनः ततः सप्तमी समावः गोष्ठेष्वा गोष्ठस्वाः। तो एवं रूपेण अत्र समासः प्रदर्शितः। अग्रे तावत् एकं वार्तिकं वर्तते यद् वार्तिकं काशिकाकारेणापि स्मृतमासीत्। चतुरः अच् प्रकरणे त्रिउपाभ्याम् उपसंख्यान् अत्र अच् प्रकरणे त्रिशब्दात् उपशब्दात् यत्र चतुर् इति शब्दः वर्तते तत्रापि अच् प्रत्ययः भवति इत्यर्थः। तो त्रयः चत्वारः यस्मिन् या यस्य चतुर्णां समीपम् इति उपचतुरायः उपगताः चत्वारः यस्य एवमपि अत्र विग्रहः भवितुमर्हति। तेन अत्र समासे सति त्रिचतुराः उपचतुराः अच् प्रत्यये समासान्ते कृते भवति। तो एवं एतस्य सूत्रस्यापि व्याख्यानम् अत्र सम्पन्नम्। अग्रे सूत्रं वर्तते ब्रह्महस्तिभ्यां वर्चसः। ब्रह्महस्तिभ्यां वर्चसः इति सूत्रविषये काशिकाकारः कथयति ब्रह्महस्तिभ्यां परः यः वर्चस् शब्दः तदन्तात् समासात् अच् प्रत्ययः भवति समासान्त प्रत्ययः। ब्रह्मणः वर्चः ब्रह्मवर्चसं हस्तिनः वर्चः हस्तिवर्चसम् एवं रूपेण अत्र भवति। अद्यपि एकं वार्तिकं वर्तते पल्यराजभ्यां चेति पल्यवर्चसं राजवर्चसम् अर्थात् पल्यशब्दः राजशब्दस्य अनयोः अपि शब्दयोः ग्रहणं भवति। अनयोः पूर्वपदयोः सतोः अर्थवर्चशब्दाः समासान्तात् प्रत्ययसमासान्तात् अच् प्रत्ययः भवति। तो एवं एतत् सूत्रस्य व्याख्यानम् अत्र कृतं भवति। अत्र भाष्यकारः केवलं पल्यराजभ्यां चेति वक्तव्यं पल्यवर्चसं राजवर्चसम् इत्येव केवलं व्याख्यानं वदति। अग्रे किमपि एतस्य विषये कथनं नास्ति। तेन ब्रह्मशब्दात् हस्तिशब्दात् पल्यशब्दात् राजशब्दात् अनन्तरं यत् उत्तरपदं वर्चस्शब्दः यस्मिन् समासे वर्तते तस्मात् वर्चसान्तात् समासात् समस्तात् शब्दात् अत्र अच् प्रत्ययः अनेन सूत्रेण भवति। तेन ब्रह्मवर्चसः हस्तिवर्चसः पल्यवर्चसः राजवर्चसः या ब्रह्मवर्चसं हस्तिवर्चसं पल्यवर्चसं राजवर्चसम् एवं भूताः प्रयोगाः सिद्ध्यन्ति। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।